सीतापदे सीतापदे राम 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 श्री राम नाम संकीर्तन की जय आंजनेय स्वामी की जय இன்று சுதந்திர தின விழா இண்டிபெண்டன்ஸ் டே இல்லையா 2026 ஆகஸ்ட் 15 சுதந்திர தினம். இந்த பாகவதம் ஆரம்பிக்கலாம், பாகவத மூலப்பாராயணம் ஆரம்பிக்கலாம். அதாவது பாகவத மகாத்மியத்திலிருந்து மூலப்பாராயணம் பண்ணலாம். அதுக்கு முன்னாடி புண்டரீகம் போடலாம். गोपिका जीवन स्मरण गोविंदा गोविंदा जय जानिकांत स्मरण जय जय राम राम हर हर नम पार्वती पदये हर हर महादेवा सिद्धि विनायक स्वामी की जय आंजनेय स्वामी की जय सद्गुरु महाराज की जय सकल साधु मंडल की जय प्रहलाद नारद पराशर पुंडरीक व्यास अम्बरीश शौनक भीष्मदाल्प्यान रुक्मांगद अर्जुन वशिष्ठ विभीषणादि पुण्यानिमान परम बाहोदान स्मरामि सीता लक्ष्मण भरत शत्रुघ्न हनुमत समेत श्री रामचंद्र परब्रह्मणे नमः कृष्णाय वासुदेवाय देवकी नंदनाय च नंदगोपकुमाराय गोविंदाय नमो नमः नमः पंकजनाभाय नमः पंकजमालिने नमः पंकजनेत्राय नमस्ते पंकजांगरे कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणामो दुःखशमनः तं नमामि हरिं परम्. गोपिका जीवनस्मरणं गोविंद गोविंद श्री हरे नमः शर्म श्री हरे नमः गोपिका जीवनस्मरण गोविंद गोविंद जय जानिकांत स्मरण जय जय राम राम आंजनेय स्वामी की जय. ओम नमो भगवते वासुदेवाय ओम नमो भगवते वासुदेवाय ओम नमो भगवते वासुदेवाय. ஸ்ரீமத் பாகவத மகாத்மியம் பத்ம புராணத்தில் சொல்லப்பட்ட 6 அத்தியாயங்கள் அப்படியே பாராயணம் பண்ணலாம். அதுக்கு முன்னாடி கீதா பிரஸ்ல போட்ட ஒரு ஸ்லோகம் பாராயணம் பண்ணிட்டு அப்படியே பாகவதம் முதல் அத்தியாயத்திலேருந்து பாகவத மகாத்மியம் பாராயணம் பண்ணலாம். कृष्णं नारायणं वन्दे कृष्णं वन्दे ब्रजप्रियं कृष्णं त्वयिवायनं वन्दे कृष्णं वन्दे प्रदासुदम्. अथ प्रथमोऽध्यायः सच्चिदानन्तरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नमः. यं प्रव्रजन्तमनुपेदमभेदकृत्यं त्वयि पायनो विरहकादर आजिहाव पुत्रेद तन्मयतया तरवो विनेदुः तं सर्वबोधहृदयं मुनिमानदस्मि नैमिषे सूदमासीनम् अभिवाद्य महामतिं कदा मृदरसास्पाद कुशलः शौणुकः प्रवृत्त. शौणुवाच अज्ञानत्वान्तवित्वं सकोटिसूर्यसमप्रभ सूदाख्याहि कदा सारं मम कर्णरसायनं भक्तिज्ञानविराहप्तो विवेको वर्तते महान् मायामोहनिरासश्च वैष्णविः क्रियते कथं यः घोरे खलो प्रायो जीवश्च असुरतां कदः क्लेशाकृन्दस्य दस्यैव स्वोदने किं परायणं श्रेयसां यद्भवेत् श्रेयः पावनानां च पावनं कृष्णप्राप्तिकरं शश्वत् साधनं तत्त्वताधुना चिन्तामणिर्लोकसुखं सुरद्रुः स्वर्गसम्पदं प्रयच्छति गुरुप्रीतः वैकुण्ठं यो हि दुर्लभं. सुदुवाच प्रीतिशौणुकचित्तेते ह्यदो वच्मि विचार्य च सर्वसिद्धान्तनिष्पन्नं संसारभयनाशनं भक्त्योगवर्तनं यश्च कृष्णसन्तोषहेतुकम् अदहं ते अभिदास्यामि सावधानदया शृणु कालव्यालमुखक्रास त्रासनिर्नाशहेतवे. श्रीमद्भागवतं शास्त्रं अलोकीरेण भाषितम् एतस्मात् अपरं किञ्चित् मनश्रुत्येन विद्यते. जन्मान्तरे भवेत् पुण्यं तदा भागवतं लभेत् परीक्षिते कथां वक्तुं सभायां संस्थिते सुखे सुधा कुम्भं गृहीत्वैव देवस्तत्र समागमन् सुखं नत्वा वदन् सर्वे स्वकार्यकुशलासुराः अदा सुधां प्रयच्छस्व गृहीत्वैव सुधामिमाम् एवं विनिमये जाते सुधाराज्ञा प्रवीयतां प्रभास्याम वयं सर्वे. श्रीमद्भागवतामृतं क्व सुधा क्व कदा लोके क्व काच क्व मणिर्महान् ब्रह्मराधो विचार्यैवम् अदा देवान् जहासः अभक्तास्तां च विज्ञाय न ततो स कदामृतं. श्रीमद्भागवती वार्ता सुराणामपि दुर्लभा राज्ञा मोक्षं तथा वीक्ष्य पुरा दादापि विस्मितः सत्यलोके तुलां बत्वा तोलयत् साधनाञ्जः लघुन्यानि जातानि गौरवेण इदं महत्. अदा ऋषिगणा सर्वे विस्मयं परमं ययुः मेणिरे भगवत् रूपं शास्त्रं भागवतं खलु पठनात् श्रवणात् सत्यवैकुण्ठफलदायकं
शब्दाहिर्णश्रुतं चैतत् सर्वदा मुक्तिदायकं सनहात्यैः पुरा प्रोक्तं नारदाय दयापरिः यद्यपि ब्रह्मसम्बन्धात् श्रुतमेतत् सुदर्शिनां शब्दः श्रवणविधिः कुमारस्तस्य भाषितः श्री सौनुवाच लोकविग्रहमुक्तस्य नारदस्य अस्तरस्य च विदिर्शवे कुतप्रीतिः संयोगः कुत्रतैः सह सोदवाच अत्र ते कीर्तयिष्यामि भक्तियुक्तं कथानकं सुखेन मम यत् प्रोक्तं रहस्यं विचार्य च एकदा हि विशालायां चत्वारः ऋषयः अमलाः सत्सङ्गार्थं समायाता अतृषस्तत्र नारदम् अमरवचुः अदं ब्रह्मन् दीनमुखः कुतश्चिन्तातुरो भवन् त्वरितं गम्यते कुत्र कुतश्चाहमनं तव इदानीं शून्यचित्तोऽसि गतवित्तो यदा जनः दवेदं मुक्तसङ्गस्य नोचिदं वदकारणं नारदोवाच अहं तु पृथिवीं यादो ज्ञात्वा सर्वोत्तमामिति पुष्करं च प्रयागं च काशीं गोदावरीं तथा हरिक्षेत्रं कुरुक्षेत्रं श्रीरङ्गं सेतुबन्धनम् एवमादिषु तीर्थेषु भ्रममाण इतस्ततः नावस्यं कुत्रचित् चर्म मनसन्तोषकारकं करुण अधर्ममित्रेण दरेयं बाधितादुना सत्यं नास्ति तपःशौचं दयादानं न विद्यते उदलं वरुणो जीवा अरगः गूढभाषिणः मन्तः सुमन्तमतयो मन्दवाक्या हि उपद्रुताः आहण्डनिरता सन्तो विरक्ताः सबरिग्रहः करुणे प्रबुधा गेहे श्याळुः बुद्धिदायकः कन्याविक्रयिनो लोपात् तम्बदीनां च कल्गणम् आश्रमा यवनीरुत्ताः तीर्थानि सद्यस्तदा देवता यदनान्यत्र दुष्टनष्टानि भूरिशः न योगिनैव सिद्धो वा न ज्ञानि सत्प्रियो नरः कलिदा वा अनिलेनाद्य साधनं भस्मतां गतम् अट्टशूला जनपदाः शिवशूला त्रिजादयः आमिन्यः केशशूलिन्यः सम्भवन्ति कलाभिः एवं पश्यन् कलेदोषान् पर्यटन् अवनिमहं यामुनं तडमापन्नः यत्र लीला हरेरभूत् तत्र सज्ज मया दृष्टं श्रूयतां तन्मुनीश्वराः एकादु तरुणी तत्र निषण्ण खिन्नमानसा वृत्तोदौ पतितौ पार्श्वे निःश्वसन्ता वचेतनं शुश्रूषन्ति प्रबोधन्ति रुदतीच्छतयो पुरः दशदिक्षु निरीक्षन्ति रक्षितार निजं बभुः विद्यमान सदस्त्रीभिः बोध्यमाण मुहुर्मुहुः दृष्ट्वा दूरात् कदत्सोऽहं कौതുकेन तदन्तिकं मां दृष्ट्वा च उत्थिता बाला विह्वला च अप्रविद्वचः बालुवाच भो साधक्षणं दिष्ट मच्चिन्तामपि नाशय दर्शनं तव लोकस्य सर्वदा अवहरं परं बहुधा तव वाक्येन दुःखशान्तिर्भविष्यति यदा वाक्यं भवेत् पूरि भवतो दर्शनं तव तदा नारदोवाच आसित्वं काव्यमोज्जेम नार्यका पद्मलोचनाः पददेव सविस्तारं स्वस्य दुःखस्य कारणं बालुवाच अहं भक्तिरिधिख्यात इमो मे तनयो मदौ ज्ञानवैराग्यनामानो कालयोगेन जज्जरौ गङ्गात्या सरितश्चेम मत्सेवार्थं समागताः तदापि न चमिश्रयः सेविदाय सुरैरपि इदानीं शृणु मत्वार्तां सच्चित्तस्त्वं दबोधन वार्ता मे विदताप्यस्ति तां श्रुत्वा सुखमावह उद्बन्ना द्रविडे साहं वृत्तिं कर्नाटके कदा क्वचिन् महाराष्ट्रे गुज्जरे जीर्णतां कदा तत्र घोरकलेद्योगात् वाखण्डैः खण्डिताङ्गकः दुर्बलाहं चिरं जाता पुत्राप्यं सहमन्दतां वृन्दावनं पुनःप्राप्य नवीनेव स्वरूपिणी जाताहं युवती सम्यक् दृष्टरूपात् साम्प्रतम् इमौद् सैदावत्र सुधौ मे क्लिश्यरश्रमात् इदं स्थानं परित्यज्य विदेशं गम्यते मया झरडत्वं समायातु तेन दुःखेन दुःखिता साहं तु तरुणी कस्मात् सुधौ वृत्तौ यमौ साहं तु तरुणी कस्मात् सुधौ वृत्तौ यमौ कुतः प्रयाणं सहचारित्वात् त्वयिपरित्यं कुतस्थितं घटते जरडा मादा तरुणौ धनया विधि अध शोचामि चात्मानं विस्मया विष्टमानसा पदयोः निधे धीमन् कारणं चात्र किं भवेत् नारदोवाच ज्ञानेनात्मनि पश्यामि सर्वमेतद्दवानके न विषादस्त्वया कार्यो हरिशब्दे करिष्यति सुदुवाच क्षणमात्रेण तज्ञात्वा वाक्यमूर्चे मुनीश्वरः नारदोवाच शृणुष्व अविहिता बाले युगोऽयं दारुणकलिः तेन रुक्त सदाचारो योगमार्गस्तपांसि च जना अहासुरा यन्ते षट् दुष्कर्मकारिणः यः सन्तो विषीदन्ति प्रहृष्यन्ति हि असाधवः तद्ये धैर्यं तु यो धीमान्
सधीरपण्डित अथवा अस्पृश्य अनवलोक्येयं शेषभारखरीतर वर्षक्रमज्जात मङ्गलं न विदृश्यते न त्वामपि सुतैः साकं कोऽपि पश्यति साम्प्रतम् उपेक्षित अनुरागन्ते जज्जरत्वेन संस्थिता वृन्दावनस्य संयोगात् वनस्त्वं तरणीनव धन्यं वृन्दावनं देन भक्तिं दृष्टति अत्र च अत्रैव गाहगा भावान् न जरामपि मुञ्चतः किञ्चित् आत्मसुखेनेह प्रसक्तिर्मन्यते अनयोः भक्तिर्वाच कथं परीक्षिता राज्ञा स्थापितो ह्यशुचिखलिः प्रवृत्ते तु खलु सर्वसारः पुत्रः कथो महान् करुणाभरेण हरिणा अप्यधर्म कथं वीक्ष्यते इमं मे संशयं चिन्त्य त्वत्वाचा सुखितस्म्यहं नारदुवाच यदि पृष्टस्त्वया बाले प्रेमतः श्रवणं कुरु सर्वं वक्ष्यामि देवत्रे अस्मलं ते गमिष्यति यदा मुहुन्त भगवान् क्ष्मां त्यक्त्वा स्वपदं गतः तद्दिनकलिरायातः सर्वसाधनबाधकः दुष्टदिग्विजये चाज्ञा धीनवश्चरणं गतः न मया मारणीयायं सारङ्ग एव सारभुक् यत्फलं नास्ति तपसा न योगेन समाधिना तद्फलं लभते सम्यक् खलु केशविकीर्तनात् एकाकारं कलिं दृष्ट्वा सारवत् सारणिरसं विष्णुराधस्थापितवान् कलिजानं सुखाय च कुकर्म आचरणात् सर्वतो निर्गतो अधुना पदार्थ संस्थिता भूमौ बीजहीनस्तुषा यदा विप्रैर्बाहवती वार्ता गेहे जने हारिदा घनलोपेन कदा सारस्तदो गतः अत्युग्रभूरिकर्माणो नास्तिका रौरवाचनाः वे अभितिष्ठन्ति तीर्थेषु तीर्थसारस्तदो गतः कामक्रोधमहालोभ दृष्टाव्याकुलचेतसः द्वे अभितिष्ठन्ति तपसि तपस्सारस्तदो गतः मनसच्च अजया लोभात् तम्बात् पाखण्डसंशयात् सहस्रम् अप्यसनाश्चैव ध्यानयोगफलं कथं पण्डितास्तु कलत्रेण रमन्ते महिषा इव पुत्रस्योत्पादने अदक्षा मुक्तिसाधने न हि वैष्णवदा कुत्र सम्प्रदायपुरस्सरा एवं प्रलयतां प्राप्तो वस्तुसारस्थले अयं तु युगधर्मो हि वर्तते कस्य दूषणम् अधस्तु पुण्डरीकाक्षः सहते निगडे स्थितः सुदुवाच यदि तद्वचनं श्रुत्वा विस्मयं परमं यदा भक्तिरुचे वधो भूयः श्रूयतां तश्च न शौनकः भक्तिर्वाच सुरक्षत्वं हि तन्योसि मद्वाक्येन समागतः साधनं दर्शनं लोके सर्वसिद्धिकरं परं जयति जगति मायां यस्य कायादवस्ते वचनरसनवेगं केवलं च आहलीय ध्रुवपदमपि आतो यत्कृपादो ध्रुवायं सकलकुशलपात्रं ब्रह्मपुत्रं नतोऽस्मि श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये भक्तिनारदसमागमो नाम प्रथमोऽध्यायः श्रीहरे नमः शरणं नमः गोपिका जीवनस्मरण गोविंद गोविंद जय जानकान्तस्मरण जय राम आंजनेय स्वामी की जय अथ द्वितीय अध्यायः नारदवाच वृथा खेदयसे बाले अहो चिंता दुरा कथं श्रीकृष्णचरणं भोजं स्मर दुःखं गमिष्यति द्रौपदी च परित्राता येन कौरवकश्मलात् पाडित गोपसुन्दर्यः स कृष्णकोपिनो गतः त्वं तु भक्तिप्रिया तस्य सततं प्राणदाधिका त्वया हुतस्तु भगवान् यादिनी च गृहेष्वपि सत्यादित्रयके बोध वैराग्य मुक्तिसाधको खलु तु केवला भक्तिः ब्रह्मसायुज्यकारिणी यदि निश्चित्य चित्रूपः शत्रुपां त्वां ससज्जः परमानन्दचिन्मूर्तिः सुन्दरीं कृष्णवल्लभां तत्त्वाञ्जलिं त्वया कृष्पृष्टं किं करोमि चैगदा त्वां तदा आज्ञापयत् कृष्णो मद्भक्तान् पोषयति च अङ्गीकृतं त्वया तत्त्वे प्रसन्न अभूत् हरिस्तदा मुक्तिं दासीं तदो दुःख्यं ज्ञानवैराग्य कापिमौ पोषणं स्वेन रूपेण वैकुण्ठे त्वं करोषि च भौमो भक्तविभोषाय छायारूपं त्वया कृतम् मुक्तिं ज्ञानं विरक्तिं च सहकृत्वा कदा भुवि कदाचित् त्वापरस्यान्तं महानन्तेन संस्थिता खलो मुक्तिः क्षयं प्राप्ता पाखण्डमयपीडिता त्वदाज्ञया गदाशीघ्रं वैकुण्ठं पुनरेव स स्मृता त्वया विचात्रैव मुक्तिरायादि आदि च पुत्रीकृत्य त्वयैमोच्य बाष्पे स्वस्यैव रक्षितुम् उपेक्षाद खलु मन्तो वृत्तजात सुधौ तव तदापि चिन्तां मुञ्चत्वम् उपायं चिन्तयाम्यहं हरिणा शत्रुषु कोऽपि युगो नास्ति वरानने तस्मिस्त्वां स्थापयिष्यामि गेहे जने अन्यधर्मान् पुरस्कृत्य महोत्सवान् तदा नाहं हरिर्दासो लोके त्वां न प्रवर्तये तदन्विताश्च ये जीवा भविष्यन्ति कलाविह
पापिनोऽपि गमिष्यन्ति निर्भयं कृष्णमन्दिरं येषां चित्ते वसेद्भक्तिः सर्वदा प्रेमरूपिणी नदे पश्यन्ति कीनाशं स्वप्ने अप्यमलमूर्तयः न प्रेतो न पिशाचो वा राक्षसो वा असुरोऽपि वा भक्तियुक्तमनस्कानां स्पर्शनेन प्रभुर्भवेत् न दवोभिर्न वेदश्च न ज्ञानेन वे कर्मणा हरिः सात्यते भक्त्या प्रमाणं तत्र गोपिकाः नृणां जन्मसहस्रेण भक्तोप्रीतिः जायते कलो भक्तिः भक्त्या कृष्णपुरस्थितः भक्तिद्रोहकरा येचते सीदन्ते जगत्त्रये दुर्वासा दुःखमावन्नः पुरा भक्तविनीन्तकः अलं दुर्वासा दुःखमावन्नः पुरा भक्तविनीन्तकः अलं प्रतिरलं तीर्थैः अलं योगिरलं मघैः अलं ज्ञानकथालाभिः भक्तिरेकैव मुक्तिदा सुदुवाच इति नारदनिर्णीतं स्वमाहात्म्यं निशम्य सा सर्वाङ्गपुष्टिसंयुक्ता नारदं वाक्यमब्रवीत् भक्तिर्वाच अहो नारदधन्योऽसि प्रीतिस्ते निश्चला न कदाचित् विमुञ्चामि चित्ते स्थास्यामि सर्वदा कृपालुना त्वया साधु मद्बाधा संसिताक्षणात् पुत्रयश्चेदना नास्ति तदो बोधय सुदुवाच तस्यावश समाकर्ण्य कारुण्यं नारदो गतः द्वयोर्बोधनमारेभे हरक्रेण विमर्तयन् मुखं संयोज्य कर्णान्ते शब्दमुच्चैः समुच्चरन् ज्ञानप्रबुध्यतां शीघ्रं रे वैराग्य प्रबुध्यतां वेदवेदान्तकोशश्च गीतापाठि ज्ञानप्रबुध्यतां शीघ्रं रे वैराग्य प्रबुध्यतां वेदवेदान्तकोशश्च गीतापाठिर्मुहुर्मुहुः बोध्यमानो तथा देन कथञ्चिच्च उत्थितौ बलात् नेत्र अणबलोकन्तौ जृम्बन्तौ सालसावुपौ भगवत्फलितौ प्रायः शुष्ककाष्ठसमाङ्गगौ क्षामतौ निरीक्षैव पुनस्वापपरायणौ ऋषिचिन्ताबलो जातः किं विधेयमयेदि च अहोनित्र कथं जाति प्रतत्वं च महत्तरं चिन्तयन्निधि गोविन्दं स्मारयामास भार्गव व्योमवाणी तदैवाबुन् मा ऋषिकित्यदामिति व्योमवाणी तदैवाबुत् मा ऋषिर्गित्यतामिति उत्तमसफलस्तेयं भविष्यति न संशयः यद्रत्तं तु सत्कर्म सुरक्षित्वं समाचर दत्ते कर्मापि दास्यन्ति साधवः साधुभूषणाः सत्कर्मणि कृते तस्मिन् सनिद्रावृत्तदानयोः गमिष्यति क्षणात् भक्तिः सर्वदा प्रसरिष्यति इत्याकाशवच स्पष्टं तत्सर्वैरपि विश्रुतं नारद विस्मयं देवे नेदं ज्ञातमिति ब्रुवन् नारदवाच अनया आकाशवाण्यापि गोप्यत्वेन निरूपितं किं वा तत्साधनं कार्यं येन कार्यं भवेत्तयोः क्व भविष्यन्ति सन्दस्ते कथं दास्यन्ति साधनं मया तु किं प्रकर्तव्यं यदुक्तं व्योमपाशया सुदुवाच तत्र त्वापपि संस्थाप्य निर्गतो नारदो मुनिः तीर्थं निष्क्रम्य पृच्छन्मार्गे मुनीश्वरान् वृत्तान्तं श्रूयते सर्वैः किञ्चित् निश्चित्य नोच्यते असात्यं केचन प्रोचुः दुर्ज्ञेयं यदि चापरे मूर्खिबोधास्तथा येतु कियन्दस्तु पलायिताः आहाकारो महानासीत् त्रैलोक्य विस्मयावहः वेदवेदान्तघोषश्च गीतापाठिर्विबोधितं भक्तिनाणविरागानां नोददृष्टत्रिकं यदा उपायो नापुरास्तीति कर्णे अजपञ्चनाः योगिना नारदेनापि स्वयं न ज्ञायते तु यत् तत्कथं शक्यते भक्तिवितरैरिह मानुषैः एवं ऋषिगणैः पृष्टैः निर्णयोक्तं दुरासदं ततश्चिन्तादुरस्वात् बदरीपणमागतः तपश्चरामि चात्रेति तदर्थं कृतनिश्चयः तावत् तदर्शपुरतः सनकादिर्मुनीश्वरान् कोटिसूर्यसमाभासान् उवाच मुनिसत्तमः नारदोवाच इदानीं भूरिवाक्येन भवद्भिः सङ्गमो अभवत् कुमार बृहदां शीघ्रं कृपां कृत्वा ममोपरि भवन्तो योगिनः सर्वे मुक्तिमन्तो बहुश्रुतः पञ्चहायेन संयुक्तः पूर्वेषामपि पूर्वजः सदा वैकुण्ठनिलया हरिकीर्तनतत्पराः लीलामृतरसोन्मत्ताः कदा मात्रैः जीविनः हरिशरणं एवं हि नित्यं येषां मुखे वचः अधकालसमाधिष्टा जरायुष्मन्नबाधदे येषां भ्रूभङ्गमात्रेण द्वारपालो हरेपुरा ओम निबोधितौ सत्यः यत्कृपादपुरं गतौ अहोवाक्यस्य योगेन दर्शनं भवतामिह अनुग्रहस्तु कर्तव्यो मयि दीने दयापरः अशरीरकिरोक्तं यत्तत् किं साधनम् उच्यताम् अनुष्ठेयं कथं तावत् प्रब्रुवन्त् सविस्तरं भक्तिज्ञानविरागाणां सुखम् उत्पद्यते कथं स्थापनं सर्ववर्णेषु प्रेमपूर्वं प्रयत्नतः कुमारौचुः मा चिन्तां गुरुदेवर्षे
हर्षं चित्ते समावह उभाय सुखसात्यत्र वर्तते पूर्व एव हि अहो नारदधन्योऽसि विरक्तानां शिरोमणिः सदा श्रीकृष्णदासानाम् अक्रणिर्योगभास्करः त्वयि चित्रणमन्तव्य भक्त्यर्थमनुवर्तिनि घटते कृष्णदासस्य भक्तेः संस्थापना सदा ऋषिभिर्बहवो लोके पन्ताण प्रकटीकृतः श्रमसात्याश्च ते सर्वे प्रायः स्वर्गबलप्रदाः वैकुण्ठसाधक पन्थ सदुगोप्य हि वर्तते तस्योपदेष्टा पुरुषः प्रायो वाक्येन लप्यते सत्कर्मदव निर्दिष्टं व्योमवाचा तु यत्पुरा तदुच्यते शृणुष्वात्य स्थिरचित्तः प्रसन्नतिः द्रव्ययज्ञस्तवो यज्ञ योगयज्ञ सदा बले स्वाध्याय ज्ञानयज्ञश्च तेदु कर्म विसूचकः सत्कर्मसूचको नूनं ज्ञानयज्ञस्पृदोपतिः श्रीमद्भागवता लाभः सद्गीतसुखादिभिः भक्तिज्ञानविराहाणं तद्घोषेण फलं महत् रजिष्यति त्वयो कष्टं सुखं भक्तिर्भविष्यति प्रलयं हि गमिष्यन्ति श्रीमद्भागवतध्वनेः भागवतध्वनेः हलेर्दोषा हिमे सर्वे सिंहशब्दात् मृगा इव ज्ञानवैराग्यसंयुक्त भक्तिप्रेमरसावः प्रतिगेहं प्रतिजनं ततः क्रीडां करिष्यति नारदोवाच वेदवेदान्तकोशश्च गीतापाठिः प्रबोधितं भक्तिज्ञानविराहाणं नोततिष्ठत्रिहं यदा श्रीमद्भागवतालाभात् तत्कथं बोधमिष्यति तत्कथा सुत्वेदत्तः श्लोके श्लोके पदे पदे चिन्तन्तु संशयं ह्यनं भवन्तमोहदर्शनः विलम्बनात्र कर्तव्यः शरणागतवत्सलाः कुमारौचुः वेदोपनिषदां साराध्याता भागवती कथा अत्युत्तमा तदोपाधि पृथक्भूतफलाकृतिः आमूलकरं रसतिष्ठन् आस्ते न स्वात्यदेत सबोयः सम्पृथक्भूतः फले विश्वमनोहरः यथारुक्ते स्थितं सद्भिः न स्वादोयोपकल्पते पृथक्भूतं हि तद्गव्यं देवानां रसवर्तनं यक्षणामपि मत्यान्तं शर्करा व्याप्य तिष्ठति पृथक्भूता च सा मिष्टा तथा भागवती कथा इदं भागवतं नाम पुराणं ब्रह्मसंहितं भक्तिज्ञानविराहाणं स्थापनाय प्रकाशितं वेदान्तवेदसुस्नादे गीताय अभिकर्तरि परिदाभवति व्यासे मुह्यते अज्ञानसागरे तदा त्वया पुरा प्रोक्तं चतुश्लोकसमन्वितं तदीयश्रवणात् सत्यः निर्बाधबाधरायणः तत्र ते विस्मयोक्येन यत प्रश्नकरो भवान् श्रीमद्भागवतं श्राव्यं शोकदुःखविनाशनं नारदोवाच यत्तर्शनं च विनिहन्त्य अशुभानि सत्यः श्रेयस्तनोति भवदुःखदवार्तितानां निःशेषशेषमुखकितकथैकबाणाः प्रेमप्रकाशकृतये शरणं गतोऽस्मि भाग्योदयेन बहुजन्म समर्चितेन सत्संगमं च लभते पुरुषो यदा वै अज्ञानहेतुकृतमोहमतान्तकार नाशं विदाय हि तदो उदयते विवेकः श्रीमत्पुराणे सूत्रग्रन्थे श्रीमद्भागवतमाहात्म्ये कुमारनारदसंवादो नाम द्वितीयोऽध्यायः। श्री हरे नमः शर्मश्वरे नमः गोपिकार्जुनस्मरण गोविंद गोविंद जय जानकान्तस्मरण जय जय राम राम आंजनेय स्वामी की जय। आदि तृतीय अध्यायः नारदोवाच ज्ञानयुक्तं करिष्यामि सुखशास्त्र कदज्वलं भक्तिज्ञानविराहाणं स्थापनार्थं प्रयत्नतः पुत्रकार्यो मया यज्ञः स्थलं तद्वाच्यतामिह महिमा सुखशास्त्रस्य वक्तव्यवेदपार्गैः कियद्दिवसे श्राव्या श्रीमद्भागवती कथा कोविद सत्र कर्तव्यो ममेदं भ्रुवतां यतः कुमारौचो शृणुनारदवक्ष्यामो विडम्बराय विवेकिने लङ्काद्वार समीपे तु तडम् आनन्तनामकं नाना ऋषिगणैर्जुष्टं देवसिद्धनिषेवितं नानातरुलदाकीर्णं नवकोमलवालुकं रम्यमेकान्तदेशस्थं हेमपद्मसुसौरभं समीपस्थजीवाणां वैरं चेतसि न स्थितं ज्ञानयज्ञस्त्वया तत्र कर्तव्यस्य प्रयत्नतः अपूर्वरसरूपाच्च कदा तत्र भविष्यति पुरस्तु निर्बलं चैव जराजीर्णकलेवरं तत्त्वयं तु पुरस्कृत्य भक्तिस्तत्र गमिष्यति यत्र भागवती वार्ता तत्र भक्त्यादिकं व्रजते कदा श्रुत्वं समागम्य तत्रिकं तरुणायते सुदोवाच एवमुक्ता कुमारस्ते नारदेन समं ततः गङ्गादलं समाचक्मः कदापाणाय सत्पराः यदा यादस्थलं ते तु तदा कोलाहलोऽप्यभूत् भूलोके देवलोके च ब्रह्मलोके तथैव च श्रीभागवतपीयूष पाणाय रसलम्बडाः धावन्तोऽप्यायुः सर्वे प्रथमं ये च वैष्णवाः बृहद्वसिष्ठश्रवणश्च गौतमो मेधाधिदेवरादो रामस्तदा घातिसुतश्च शाकुलो बृहण्डपुत्रात्र च पिप्पलादाः योगेश्वर व्यासपराशरौ च छायाशुको जाजलिजक्ष्णुमुख्यः सर्वाप्यमी मुनिगणाः सहपुत्रशिष्याः शस्त्रिभिरायुर् अधिप्रणयेन युक्तः वेदान्तानि च वेदाश्च मन्त्रस्तन्त्राः समूर्तयः
दशसप्तपुराणानि षट्शास्त्राणि तथा युयुः गङ्गात्यः सरितस्तत्र पुष्करादि सरांसि च क्षेत्राणि च दश सर्वा दण्डकादिवनानि च नहादयो ययुस्तत्र देवगन्धर्वदानवः गुरुत्वा तत्र नायादान् भृगु सम्बोध्य चाणयत् दीक्षिता नारदेनाद तत्तमासनम् उत्तमं कुमारवन्तिता सर्वैः निषेधु कृष्णतत्परः वैष्णवाच्च विरक्ताश्च न्यासिनो ब्रह्मचारिणः मुखभागे स्थितास्ते च तदग्रे नारदस्थितः एकभागे ऋषिगणाः तदन्यत्र दिवौकसः वेदोपनिषदो अन्यत्र तीर्थान्यत्र स्त्रियो अन्यतः जयशब्दो नमःशब्दः शङ्खशब्दस्तदैव च चूर्णराजप्रसूनानां निक्षेप सुमहान् अभूत् विमानानि समारुह्य कियन्तु देवनायकः कल्पवृक्षप्रसूनैस्तान् सर्वं तत्र समागिरन् सुदवाच एवं देषु एकचित्तेषु श्रीमद्भागवतस्य च माहात्म्यम् उचिरे स्पष्टं नारदाय महात्मने कुमारौचुः अदिते वर्ण्यते अस्माभिर्महिमा शोकशास्त्रजः यस्य श्रवणमात्रेण मुक्तिकरतले स्थिता सदा सेव्या श्रीमद्भागवती कथा यस्याः श्रवणमात्रेण हरिचित्तं समाश्रयेत् ग्रन्थ अष्टादशसाहस्रो द्वादशस्कन्धसंहितः परिषत्सुखसंवादः शृणुभागवतं च तत् तावत् संसारचक्रे अस्मिन् भ्रमते अज्ञानतपुमान् यावत् कर्णकथा नास्ति सुखशास्त्रकथाक्षणं किं सुधैर्बहुभिः शास्त्रैः पुराणश्च भ्रमापहैः एवं एकं भागवतं शास्त्रं मुक्तिदानेन गच्छति कदा भागवतस्यापि नित्यं भवति यद्गृहे तद्गृहं तीर्थरूपं हि वसतां पापनाशनम् अश्वमेधसहस्राणि वाजपेयशतानि च सुखशास्त्रकथायाश्च कलां नार्हन्ति षोडशीं तावत् पापानि देहे अस्मिन् निवसन्ति तपोधनः यावन्न श्रूयते सम्यक् श्रीमद्भागवतं नरैः न गङ्गा न गया काशी पुष्करं न प्रयागकं सुखशास्त्रकथायाश्च फलेन समदां नयेत् श्लोकार्थं श्लोकपादं वा नित्यं बाहुदोद्भवं पटस्वस्वमुखेनैव यदिच्छसि परां गतिं वेदादिर्वेदमादा च पौरुषं सूक्तमेव च त्रयी भागवतं चैव द्वादशाक्षर एव च द्वादशात्मप्रयागश्च कालः संवत्सरात्मकः ब्राह्मणश्च अग्निहोत्रं च सर्वे द्वादशी तथा तुलसिश्च वसन्तश्च पुरुषोत्तम एव च एदश सत्त्वतप्राप्तिः न पृथक् भावयिष्यति यश्च भागवतं शास्त्रं वाचयेत् अत्वतो अनिशं जन्मकोटिकृतं पापं नश्यते नात्र संशयः श्लोकार्थं श्लोकपादं वा पठेत् भागवतं च यः नित्यं पुण्यम् अवाप्नोति राजसूय अश्वमेधयोः उक्तं भागवतं नित्यं कृतं च हरिचिन्तनं तुलसीभूषणं चैव ध्येरणं सेवनं समम् अन्तकाले तु येनैव श्रूयते सुखशास्त्रवाक् प्रीत्या तस्यैव वैकुण्ठं गोविन्दोऽपि प्रयच्छति अंतकाले तु येनैव श्रूयते सुखशास्त्रवाक् प्रीत्या तस्यैव वैकुण्ठं गोविन्दोऽपि प्रयच्छति हेमसिंहयुधं चैदत्य वैष्णवाय तथादिच्च कृष्णेन सखसायुज्यं स पुमां लभते ध्रुवम् आजन्ममात्रमपि येन षडेन किञ्चित् चित्तं विधाय सुखशास्त्रकथानपीत चाण्डालवश्च करवत् पददेन नीदं मिथ्यास्वजन्मचरणि जनिदुःखवाचा जीवश्च वो निगदितः सदुपापकर्म येन श्रुतं सुखकथा वचनं न किञ्चित् तिक्तं नरं पशुसमं वसुसमं भुविपारुरूपम् एवं वदन्ति दिविदेव समाजमुख्याः दुर्लभैव कथा लोके श्रीमद्भागवतोद्भवा कोटिजन्मसमुत्थेन पुण्येनैव लप्यते तेन योगनिधे धीमन् शोधव्य सा प्रयत्नतः ज्ञानं नियमो नास्ति सर्वदा श्रवणं मदं सत्येन ब्रह्मचर्येण सर्वदा श्रवणं मदम् असक्यत्वात् खलु बोध्यो विशेषो अत्र स्थाक्नीय मनोवृत्तिजयश्चैव नियमाचरणं तदा दीक्षां कर्तुम् असक्यत्वात् शब्दः श्रवणं मदम् श्रद्धाश्रवणे नित्यं मागे तावत् यद्बलं तद्बलं सुखदेवेन शब्दः श्रवणे कृतं मनसश्च अजयात्रोकत् पुंसं चैवायुषक्षयात् कलेर्दोषबहुत्वाश्च शब्दः श्रवणं मदं यत्फलं नास्ति तपसा न योगेन समाधिना अनायासेन तत्सर्वं शब्दः श्रवणे लभेत् यज्ञात् गज्जति शब्दाहो गज्जति व्रतात् तपसो गज्जति प्रोच्चैः तीर्था नित्यं हि गज्जति योगात् गज्जति शब्दाहो ध्यानश्च गज्जति किं ब्रह्म गज्जनं तस्य रे गज्जति सौनकोवाच स आश्चर्यं एतत् कथितं कथानकं ज्ञानादिधर्मान् विघ्नय्य साम्प्रतं निश्चयस्य भागवतं पुराणं जातं कुतो योगविदादिसूचकं उवाच यदा कृष्णधरां त्यक्त्वा स्वपदं गन्तुमुद्यतः एकादशं परिश्रुत्याप्युत्तमो वाक्यमब्रवीत् उतोवाच त्वं तु यास्यसि गोविन्द भक्तकार्यं विधाय च मच्चित्ते महती चिन्ता तां श्रुत्वा सुखमावह आहुद अयं कलिर्घोरो भविष्यन्ति पुनः कलह
तत्सङ्गेनैव सन्तोऽपि गमिष्यन्ति उक्रदां यदा तदा भारवती भूमिः गोरूपेयं कमाश्रयत् अन्यो न दृश्यते च त्राता तत्त कमललोचन अध सत्सु तयां कृत्वा भक्तवत्सल मां व्रज भक्तात्मं सगुणो जातो निराघरो अभिचिन्मयः तत्तयोगेन ते भक्तः कथं स्थास्यन्ति बोधले निर्गुणोपासने कष्टम् आदर्श किञ्चित् विचारय विद्युत्वच श्रुत्वा प्रभासे अचिन्तयत् हरिः भक्तावलम्बनार्थाय किं विधेयं मयेति च स्वकीयं यद्भवेत् तेजः तच्च बाहुवते दत्त तिरोधाय प्रविष्टोऽयं श्रीमद्भागवतार्णवं तेनैव वाङ्मयी मूर्तिः प्रत्यक्षा वर्तते हरिः सेवनात् श्रवणात् पाठात् दर्शनात् पावनाशिनी शब्दः श्रवणं देन सर्वेभ्यप्यधिकं कृतं साधनानि तिरस्कृत्य खलु धर्म अयं विरितः दुःखदारिद्र्य दौर्भाग्य पापप्रक्षालनाय च कामक्रोधजयात्मिभिः खलु धर्म अयं विरितः अन्यथा वैष्णवी माया देवैरभिसुद्धश्च च कथं त्यज्य भवेत् बुम्भिः शब्दः अथ प्रकीर्तितः स्तुतवाच एव नखाः श्रवणोरधर्मे रहास्यमाणे ऋषिभिः सभायाम् आश्चर्यम् एकं संवुत्तदानीम् अदुच्यते संशृणुश्रवणतत्त्वं भक्तिसुदौ तरुणौ गृहीत्वा प्रेमैकरूपा सहसाभिरासीत् श्रीकृष्ण गोविन्द हरे मुरारे नादेति नामानि मुहुर्वदन्ति दांशा कथं भागवतार्थभूषां सुचारवेषं तदृशुः सदस्यः कथं प्रविष्टा कथमाहदेयं मध्ये मुनिनां यदि तर्कयन्तः ओचुकुमार वचनं तदानीं कदा ततो निष्पादितातुनेयं एवं गिरस्य सा ससुधा निशम्य तत् सनत्कुमारं जगादनम्रा भक्तिरुवाच भवद्भिरत्यैव कृतास्मि पुष्टा कलिप्रनष्टापि कथारसेन क्वाहं दृष्टां यधुना ब्रुवन्तु ब्राह्म इदं तां गिरमुचिरेते भक्तेषु गोविन्द स्वरूपकर्त्री प्रेमगदत्री भवरोगहन्त्री सात्वं च तिष्ठस्व सुधर्य संश्रय निरन्तरं वैष्णवमानसानि ततोऽपि दोषः कलिजा इमे त्वां द्रष्टुं न सक्ता प्रभो अभिलोके एवं तदाज्ञावसरे अभिभक्तिः तदा निषण्ण हरिदासचित्ते सकलभुवनमध्ये निर्धनास्त्याभिधन्या निवसति हृदि येषां श्रीहरिर्भक्तिरेका हरिरपि निचलोकं सर्वदादो विहाय प्रविशति हृदि तेषां भक्तिसूत्रो वणतः ब्रूमात्यते किम् अधिकं महिमानम् एवं ब्रह्मात्मकस्य भुवि भागवताभितस्य यत् संशया निगदिते लभते सुभक्ता शोधापि कृष्णसमदाम् अलमन्ये तन्महि श्री पद्मपुराणे उत्तरकाण्डे श्रीमद्भागवत माहात्म्ये भक्तिकष्टनिवर्तनं नाम तृतीय अध्यायः। श्री हरे नमः शरण शरण नमः गोविंद गोविंद जय जानिकांत स्वामी जय जय राम राम आंजनेय स्वामी की जय सीतापति राम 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 श्री हरे नमः शरण नमः शरण नमः गोपिका जीवन स्मरण गोविंद गोविंद जय जानिकांत स्वामी जय जय राम राम आंजनेय स्वामी की जय सदगुरु महाराज की जय सकल साधुमल की जय नालादत्यायं अथ शब्दाध्यायः सुतवाच अथ वैष्णवचित्तेषु दृष्ट्वा भक्तिमलौकिकं यजलोकं परित्यज्य भगवान् भक्तवत्सलः वनमाळि कणश्यामः पीतवासमनोहरः काञ्चीकलापरुचिरो लसन्मुकुटकुण्डलः त्रिभङ्गललितश्चारु कौस्तुभेन विराजितः कोडिमन्मथलावण्यो हरिचन्दनसच्चिदः परमानन्दचिन्मूर्तिः मधुरो मुरलीधरः आविवेशस्वभक्तानां हृदयानि अमलानि च वैकुण्ठवासिनो ये च वैष्णवभक्तवादयः तत्कदा श्रवणार्थं ते गूढरूपेण संस्थिताः तदा जय जयारावो रसपुष्टिरलौकिकी चूर्णप्रसूनवृष्टिश्च महुशङ्करोऽप्यभूत् तत्सभा संस्थितानां च देहगेहात्मविस्मृतिः दृष्ट्वा च तन्मयावस्थां नारदवाक्यमब्रवीत् अलौकिक अयं महिमा मुनीश्वराः शब्दाहजन्यो अत्यविलोकितो मया मूढाशरा ये पशुपक्षिणा अत्र सर्वे अपि निष्पापतमा भवन्ति अधोन्द्रलोके नास्ति किञ्चित् चित्तस्य सोदाय खलु पवित्रम् अहोगविध्वंसकरं तदैव कदा समानं भुवि नास्ति न चान्यत् कदा समानं भुवि नास्ति चान्यत् के विशुद्ध्यन्ति वदन्तु मह्यम्
शब्दाह यज्ञेन कदामयेन कृपालिभिर्लोकहितं विचार्य प्रकाशित कोऽपि नवीन मार्गः कुमारौचुः ये मानवा पापकृतस्तु सर्वदा सदा दुराचार रदा विमार्गगाः क्रोधाग्निदग्धाः पुरिराष्ट्रकामिनः शब्दाः यज्ञेन खलो पुनन्ति ते सत्येन हीना पितृमातृदोषगाः तृष्णाकुलाश्चाश्रमधर्मवर्जिताः एतांबिका मत्सरुणविहिंसकाः शब्दाः यज्ञेन खलो पुनन्ति ते पंचोक्रपापात् छलचत्मकारिणः क्रूरा पिशाचा इव निर्दयाश्च ये ब्रह्मस्पपुष्टा व्यभिचारकरणः शब्दाः यज्ञेन खलो पुनन्ति ते कायेन वाचा मनसा विपातकं नित्यं प्रकुर्वन्ति षडा हटेन ये परस्पपुष्टा मलिना दुराशयाः शब्दाः यज्ञेन खलो पुनन्ति ते अत्र ते कीर्तयिष्यामि इतिहासं पुरातनं यस्य श्रवणमात्रेण पापहानि प्रजायते तुंगपत्र तडे पूर्वम् अवुत्पत्तनम् उत्तमम् यत्र वर्णस्वधर्मेण सत्य सत्कर्म तत्पराः आत्मदेव पुरे तस्मिन् सर्ववेद विशारदः शौदस्मात्तेषु निष्णादे द्वितीये भास्करः भिक्षुको वित्तवान् लोके तत्प्रिया तुन्दरी स्पर्धा स्ववाक्यस्थापिका नित्यं सुन्दरी सुकुलोद्भवा लोकवर्तरदा क्रूरा प्रायशो बहुजल्पिका सोराचग्रहगत्यशो कृपण कलहप्रिया एवं निवसदो प्रेम्णा तंबत्यो रममाणयोः अर्थ कामस्तयोरासन्न न सुगाय गृहादिकम् अर्थः कामस्तयोरासन्न सुगाय गृहादिकं पश्चाद्धर्म समारप्ताः ताभ्यां सन्तान हेतवे गोपि हिरण्यवासांसि येनेप्य यच्छदत् सदा धनार्थं धर्ममार्गेण ताभ्यां नीदं तदापि च न पुत्रो न विवाहपुत्री तदचिन्ता दुरोपृशम् तदचिन्ता दुरोपृशम् एकदा सत्वजो दुःखात् गृहं त्यक्त्वा वनं गतः मध्याह्ने दूषितो जातस्तडागं समुभयवान् पीत्वा जलं निषन्नस्तो प्रजादुःखेन कर्षितः मुहूर्तादपि तत्रैव सन्न्यासी कश्चिदागतः दृष्ट्वा पीतजलं तं तु विप्र यादस्तदन्तिकं नत्वा च पादयोस्तस्य निष्पसन्न संस्थितपुराः यदिर्वाच कथं रोदिषि विप्रत्वं कादे चित्त बलियसि वदत्वं सत्वरं मह्यं स्वस्य दुःखस्य कारणम् वदत्वं सत्वरं मह्यं स्वस्य दुःखस्य कारणं ब्राह्मणोवाच किं ब्रवीमि ऋषे दुःखं पूर्वपापेन संचितं मदीया पूर्वजास्तोयं कवष्टम् उपपुञ्चते मत्तत्तं नैव कृष्णन्ति इत्यदेवात् विजादियः प्रजादुःखेन शून्योऽहं प्राणं त्यक्तुम् इह गतः दिग्जीवितं प्रजाहीनं दिक्गृहं च प्रजां विना दिक्तनं चाणपत्यस्य दिक्कुलं सन्ततिं विना पाल्यते या मया धेनुः सा वन्त्या सर्वदा भवेत् यो मया लोभितो वक्षः स्वपि बन्धित्वम् आश्रयेत् यत्फलं मत्गृहायादं तश्च शीघ्रं विनश्यति निर्वाकस्य आणपत्यस्य किमदो जीवितेन मे यत्यक्त्वा सर्वरोदोच्चैः तत्पार्श्वं दुःखपीडितः तदा तस्य यदश्चित्ते करुणाभूत् गरीयसि तद्बालाक्षरमालं च वाचयामास गो योगवान् सर्वं ज्ञात्वा यदि पश्चात् विप्रमुचे सविस्तरम् यदुर्वाच मुञ्चज्ञानं प्रचारूपं बलिष्ठकर्मणो गतिः विवेकं तु समासाद्य तज संसारवासनां शृणु विप्र मया देयाद्य प्रारब्धं तु विलोकितं शब्दजन्मावधि दवपुत्रो नैव च संदते सहुलो दुःखम् अवाभाङ्ग पुरा तदा रे मुञ्जात्य कुटुम्बासं सन्न्यास सर्वदा सुखं ब्राह्मणोवाच विवेकेन भवेत् किं मे पुत्रं देहि बलादपि नो चेत् त्यजाम्यहं प्राणंस्तु अक्रे शोकमूर्छितः पुत्रादि सुखहीन अयम संन्यास शुष्क एव हि गृहस्थ सरसो लोके पुत्र समन्वितः
यदि विप्र आग्रहं दृष्ट्वा प्राब्रवीत् स तपोधनः चित्रकृत कथकष्टं वेदिलेख विमार्जनात् न यास्यसि सुखं पुत्रात् यदा दैव हदोद्यमः अधो हडेन युक्तो असि ह्यत्यनं किं वाताम्यहं तस्याग्रहं समालोक्य फलमेकं स दत्तवान् इदं भक्ष्य पत्न्यत्वं तद पुत्रो भविष्यति सत्यं शौचं तया दानम् एकभक्तं तु भोजनं वर्षावधि स्त्रिया कार्यं तेन पुत्रादि निर्मलः एवमुक्त्वा ययो योगी विप्रस्तु गृहमागतः पत्न्या पाणुं फलं तत्त्वा स्वयं यादस्तु कुत्रचित् करुणीकुटिला तस्य सज्जक्रे च रुरोधः अहो चिन्ता ममोत्पन्ना फलं चाहं न भक्षये फलभक्षेण गर्भः स्यात् गर्भेण उदरवर्तिता स्वल्पभक्षं तदा शक्तिः गृहकार्यं कथं भवेत् दैवाद्घाडि व्रजेत् ग्रामे फलायद् गर्भिणी कथं सुगमं निवसेत् गर्भस्थं पक्षे कथम् उत्सृजेत् दिर्यक्छेदाखदो गर्भः कदा मे मरणं भवेत् प्रसूदो तारुणं दुःखं सुकुमारी कथं चहे मन्तायमयि सर्वस्वं ननन्ता संहरेत् तदा सत्यशौचादिनियमो दुराराध्य स दृश्यते धारणे पारणे दुःखं प्रसूतायाश्च वर्तते वन्द्या वा विधवा नारी सुखिनी चेदि मे मतिः एवं कुतर्कयोगेन तत्फलं नैव भक्षितं पत्यापृष्टं फलं भुक्तं चेदि दयेरितम् एकदा भगिनी तस्याः तत्गृहं स्वेच्छया अदक्रे गदितं सर्वं चिन्तयं महदि हिमे दुर्बलाधेन दुःखेन क्षणिज करवाणि किं सब्रवीन् मम गर्भो अस्ति तं दास्यामि प्रसूदितः तावत्कालं सगर्भेव दिष्टगृहे सुखं वेत्तं त्वं मत्पदेर्यच्च सदे दास्यति बालकं षाण्मासिको मृदो बाले इति ब्रोहो वदिष्यति तं बालं पोषयिष्यामि नित्यमाहत्यते गृहे फलमर्पयतेन्वैत्वं परीक्षार्थं तु साम्प्रतं तत्तदाचरितं सर्वं तदैव स्त्रीस्वभावतः अधकालेन सा नारी प्रसूता बालकं तथा आनीय जनको बालमप्रहस्य तुन्दुलिं तदो तया च गदितं पत्रेः प्रसूतः सुखमर्पकः लोकस्य सुखमुत्पन्नम् आत्मदेव प्रचोदयात् तदो दानं त्वचादित्य जातकर्म विताय च गीतवादित्रकोशाभूत् तद्वारे मङ्गलं बहु पर्त्रक्रप्रवित् वाक्यं स्तन्यं नास्ति कुचे मम अन्यस्तन्येन निर्तक्तः कथं पुष्णामि बालकं मत्सुस्य प्रसूताय मृदो बालस्तु वर्तते तामाहर्य गृहे रक्षसादे अल्पं पोषयिष्यति पदिना तत्कृतं सर्वं पुत्ररक्षणहेतवे पुत्रस्य तुन्दुकारिति नाममात्र प्रतिष्ठितं 3 मासे निर्गते ख्यात साधेन स्वशिपे अर्पकं सर्वाङ्गसुन्दरं दिव्यं निर्मलं कनकप्रभं दृष्ट्वा प्रसन्न विप्रस्तो संस्कारेण स्वयमाददे मत्वाश्चर्यं जनाः सर्वे तदृक्षाक्तं समागतः वाक्योदयो अदनाचाद आत्मदेवस्य पश्यत जन्म बालप्रसूतस्तु देवरूपीति कौतुकं न ज्ञातं तत् रहस्यं तु केनापि विधियोगतः गोकर्णं तं सुतं दृष्ट्वा गोकर्णं नाम चाकुरत् कियत्कालेन दौ जातो तरुणौ धनया उभौ गोकर्णपण्डितो ज्ञाने तुन्दुकारि महाकलः स्नानशौचक्रियाहीनो दुर्भक्षिक्रोधवर्तितः दुष्परिकरः कर्ता च शवहस्तेन भोजनं चौर सर्वजनत्वेषि परवेस्म प्रदीपकः धारणाय आत्मकान्तत्वा सत्यकोपे प्रज्ञापादयत् हिंसक शस्त्रधारिच दिनान्तानां प्रबीटकः चाण्डालविरतो नित्यं पाशहस्त स्वसङ्गतः तेन वैश्याकुसङ्ख्येन पितृं वित्तं तु नाशितम् एकदा पितरौ दाट्य पात्राणि स्वयमाहरत् तत्पिता कृपणप्रोच्चिः धनहीनो रुरोधः वन्द्यत्वं तु समीचीनं कुपुत्रो दुःखदायकः क्व तिष्ठामि क्व गच्छामि क्व मे दुःखं व्यपोहयेत् प्राणं त्यजामि दुःखेन हा कष्टं मम संस्थितं तदानीं तु समागत्य गोकर्णो ज्ञानसंयुतः बोधयामास जनकं वैराग्यं परिदर्शयन् असार खलु संसारो दुःखरूपी विमोहकः सुदकस्य धनं कस्य स्नेहवान् ज्वलिते अनिशं नचेन्द्रस्य सुखं किञ्चित् न सुखं चक्रवर्तिनः सुखमस्ति विरक्तस्य मुनिर्एकान्तजीविनः मुञ्चज्ञानं प्रचारूपं मोहदो नरके गतिः निपतिष्यति देहोऽयं सर्वं त्यक्त्वा वनं व्रज तत्वाक्यं तु समाकर्ण्य पन्तुकामः प्रब्रवीत् किं कर्तव्यं वने ताद तत्त्वं बत सविस्तरम् अन्तगोपे स्नेहपाशे भक्तः पंगुरहं षडः कर्मणा पतितो नूनं मामुत्तर दयानिधे गोकर्णोवाच देह अस्ति मांसरुधिरे
अभिमदित्य च त्वं जाया सुधादिश सदा ममोदा विमुच्य पश्यानिशं जगदितं क्षणभङ्गनिष्ठं वैराग्यराघरसिको भवद्भक्तिनिष्ठः धर्मं भजस्व सततं त्यजलोकधर्मान् सेवस्व साधुपुरुषान् जहि कामतृष्णाम् अन्यस्य दोषगुणचिन्तनम् आशु मुक्त्वा सेवा कदा रसमहो नितरां पिबत्वम् एवं सुतोक्ति वशतो अभिगृहं विहाय यादो वनं स्थिरमधिर् षड् गतषष्टिवर्षः युक्तो हरिर् अनुदिनं परिचर्य यासु श्रीकृष्णम् आभरणीयदं दशमस्य पाडात् इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवत महात्म्ये विप्रमोक्षो नाम चतुर्थोऽध्यायः। श्री हरे नमः शर्मेश्वरे नमः गोविगार्जुनस्मरण गोविंद गोविंद जय जानकान्त स्मरण जय जय राम राम आंजनेय स्वामी की जय। अथ पंचमाध्यायः सुदोवाच पितर्युवरदे विधेन जननी ताडिता पुरुषं क्व वित्तं तिष्ठति ब्रूहि ह्यनिश्य रक्तज्ञान चेत् एतद्वाक्य संद्रासात् जनन्या पुत्रदुःखतः को वे पादकृतो रात्रौ ध्येनसा निधनं कदा को कर्णस्यत्र यात्रार्थं निर्गतो योगसंस्थितः न दुःखं न सुखं वदस्य न वैरिणापि बान्धवः तुन्दुघारे गृहे अधिष्ठत् पञ्चपन्यवधूव्रतः अत्युग्रकर्मकर्ता च तत्पोषण विमूढतिः एकदा कुरडास्तस्तु भूषणान्यभिलिप्सवः तदत्तं निर्गतो गेहात् कामन्तो मृत्युमस्मरन् यदसदश्च संहृत्य वित्तं वेश्म पुनर्गतः ताप्यो आयच्छत् वस्त्राणि भूषणानि कीयन्ति च बहुवित्तचयं दृष्ट्वा रात्रौ नार्यो व्यचारयन् चौर्यं करोत्यसौ नित्यम् अधो या राजा गृहीष्यति वित्तं हृत्वा पुनश्चैनं मारयिष्यति निश्चितम् अधो अर्थगुप्तये गूढम् अस्माभिः किं न हन्यते निहत्यैनं गृहीत्वार्थं यास्यामो यत्र कुत्रचित्ते यदिता निश्चयं कृत्वा सुप्तं सम्पत्य रश्मिभिः पाशं खण्डे निधायास्य तन्मृत्युमुपचक्रमुः त्वरितं न ममारासो चिन्तायुक्तस्तथा भवन् तप्ताङ्गरस समूहांश्च तन्मुखे दिचक्षुभिः अग्निज्वाला अधिदुःखेन व्याकुलो नितनं गतः तं देहमुपचिर्गते प्राय साहसिका स्त्रियः न ज्ञानं तत्र हस्यन्तु केन भेदं तदैव च लोकैः पृष्टाः वदन्ति स्म दूरं यादप्रियोहिनः आगमिष्यति वर्षेऽस्मिन् यत्तलोभे विकर्षितः स्त्रीणां नैव तु विश्वासं दुष्टानां कारयद्बुधः विश्वासये स्थितो भूमूढः स दुःखैः परिभूयते सुधामयं वचो यासां कामिनं रसवर्तनं हृदयं सुरधाराभं प्रियकोणामयोषितं संहृत्य वित्तं यादाः वरड बहुपत्रिकाः तन्दुघारि बहुभूवाद महान् प्रेतकुकर्मदः वात्युरूपधरो नित्यं धावन् दशदिशो अन्तरम् सीताधव फलिक्लिष्टो निराहार पिपासितः न लेवे शरणं क्वापि हा दैवेति मुहुर्वदन् कियत्कालेन को कर्णो मृदं लोहात् अबुध्यते अनादं तं विदित्वैव गया श्राद्धम् अचिकरत् यस्मिन् तीर्थे तु संजाति तत्र श्राद्धम् अवर्तयत् एवं भ्रमन् स गोकर्णः स्वपुरं समुपेयवान् रात्रौ गृहाङ्गणे स्वप्तम् आहुतो अलक्षित परैः तत्र सुप्तं स विज्ञाय तुन्दुघारि स्वपान्तवम् निषेध दर्शयामास महारौद्रधरं बभुः सकृन्मेष सकृत् अस्ति सकृच्च महिषा अभवत् सकृदिन्द्रः सकृच्चाग्नि पुनश्च वरुषो अभवत् वैपरीत्यम् इदं दृष्ट्वा को कर्णो धैर्यसंयुतः अयं दुर्गतिः कोऽपि निश्चित्याद तमब्रवीत् कोऽनुवाच कष्टं वक्रधरो रात्रौ कुतो याद दशामिमां किं वा प्रेतपिशाच वा राक्षसो असिति शंसनः सुदुवाच एवं पृष्ठस्तदा देन रुरोदोच्चैः पुनः पुनः अशोक्तो वचनोच्चारे संज्ञामात्रं चकारः तदाञ्चलौ जलं कृत्वा को कर्णस्थम् उदैर्यत् तत्सेकः हतपावो असौ प्रवक्तुं वो चक्रमे प्रेतोवाच अहं राधा त्वदीय अस्मि तुन्दुघारीति नामतः स्वकीयेनैव दोषेण ब्रह्मत्वं नाशितं मया कर्मणो नास्ति संख्या मे महाज्ञाने विवर्तिनः लोकानां हिंसकस्वहं स्त्रीभिर्दुःखेन मारितः अध प्रेतत्वम् आपन्नः दुर्दशं च वहाम्यहम् वादाहारेण जीवामि दैवाधीन फलोदयात् अहो पन्त कृपा सिन्धो प्रादर्मामाशु मोचय कोकर्ण वचनं श्रुत्वा तस्मै वाक्यम् अदाब्रवीत् कोकर्णोवाच तदत्तं तु कया बिण्डो मया तत्त्वविधानतः तत्कथं नैव मुक्तोऽसि ममाश्चर्यम् इदं महत् कया शतान्न मुक्तिश्चेत् उपायो नापरस्तिः किं विधेय मया प्रेत
तत्त्वं सविस्तरम प्रेदवाच कया शास्त्र सदेनापि मुक्तिर्मे न भविष्यति उपायम् अवरं कञ्चित्वं विचार्य साम्प्रतम् एतद्वाक्यमाहन्य गोकर्णो विस्मयं गतः सदशास्त्रेण मुक्तिश्चेत् असाध्यं मोचनं तव इदानीं तु निजं स्थानम् आदिष्टप्रेतनिर्भयः तन्मुक्ति साधकं किञ्चित् आचरिष्य विचार्यं च तुन्दुकाले निजस्थानं ध्यानादिष्टस्ततो गतः गोकर्णचिन्तयामास तां रात्रिं न ततत्यगात् ततस्त प्रातस्तमाहतं दृष्ट्वा लोकः प्रीत्या समागतः तत्सर्वं कथितं तेन यच्छादं च यदा दिशि वेत्वांसयोगनिष्ठाश्च ज्ञानिनो ब्रह्मवादिनः तन्मुक्तं नैव ते पश्यन्तः शास्त्रसंशयान् तदा सर्वैः सूर्यवाक्यं तन्मुक्तस्थापितं परम गोकर्णस्तम्भनं चक्रे सूर्यवेगस्य वै तदा तप्यं नमो जगत्साक्षिणे ब्रूहि मे मुक्तिहेतुकं तत्सत्त्वा दूरतसुर्यः स्फुटम् इत्यप्यभाषत श्रीमद्भागवतान् मुक्तिः शब्दाहं वाचनं गुरु इति सूर्यवाच सर्वैः धर्मरूपं तविश्रुतं सर्वे अब्रुवन् सप्रयत्नेन कर्तव्यं सुकरं त्रिदं गोकर्णो निश्चयं कृत्वा वाचनार्थं प्रवर्तितः तत्र संश्रवणात्ताय देशक्रामात् जना ययुः पंगु अंधवृत्तमन्दाश्च तेऽपि पापक्षयाय वै समाजस्तु महान् जातो देवविस्मयकारकः यदि वासनम् आर्स्ताय गोकर्ण अकथयत् कथां स प्रेतोऽपि तदा आयातः स्थानं पश्यन्नितस्ततः शब्दग्रन्थियुतं तत्र पश्यत् केचकम् उच्छ्रितम् तन्मूलचित्रमावेश्य श्रवणार्थं स्थितो ह्यसो वादुरूपी स्थितिं कर्तुम् अशक्तो वंशमाविशत् वैष्णवं ब्राह्मणं मुख्यं स्वोदारं परिकल्प्य सः प्रथमस्कन्धतः स्पष्टम् आख्यानं तेणुजाकरोत् दिनान्ते रक्षिता गाथा तदा चित्तं बभूवः अंशके ग्रन्थिभेदो अभूत् स शब्दं पश्यतां सदां तृतीय अग्नि तदा सायं तृतीय ग्रन्थिभेदनम् तृतीय अग्नि तदा सायं तृतीय ग्रन्थिभेदनम् एवं शब्ददिनश्चैव शब्दग्रन्थि विभेदनम् कृत्वा स द्वादशस्कन्ध श्रवणात् प्रेरितां जहुः दिव्यरूपधरो जातस्तुलसी ताममण्डितः पीतवास गणश्यामं मोहडि कुण्डलान्वितः ननाम भ्रातरं सत्यो गोकर्णमिति च अब्रवीत् त्वयाहं वोचितो भ्रन्तो कृपया प्रेतकस्मात् धन्या भागवती वार्ता प्रेतपीडा विनाशिनी शब्दः अभि तथा धन्यः कृष्णलोक फलप्रदः कम्पन्ते सर्वपापानि शब्दः श्रवणे स्थिते अस्माकं प्रलयं सत्यः कदा चयं करिष्यति आत्मं शुष्कं लघुस्थूलं वाङ्मन कर्मभिः कृतं श्रवणं विदहेत् पापं पापः समितो यदा अस्मिन् वै भारतदेवर्षे सूर्यभिर्देव संसदि अकदा श्राविणां पुंसां निष्फलं जन्मकीर्तितं किं मोहद रक्षितेन सुपुष्टेन बलियसा अध्रुवेन शरीरेण सुखशास्त्रकथां विना अध्रुवेन शरीरेण सुखशास्त्रकथां विना अस्थिस्तंभं स्नायुपत्तं मांसशोणितलेपितं चर्मावणत्तं दुर्गन्धं पात्रं मूत्रपुरीशयोः जराशोकविपाकर्तं रोगमन्दिरमातुरं दुष्पुरं दुत्तरं दुष्टं सदोषं क्षणभङ्गुरं कृमिविड्भस्मसंख्यान्तं शरीरमिति वर्णितम् अस्थिरेण स्थिरं कर्म कुतो अन्यम साधयन्नहि यत्पादसंशतं चान्नं सायं तश्च विनश्यति तदीय रससम्पुष्टे काये का नाम नित्यदा शब्दः श्रवणाल्लोके प्राप्यते निगडे हरिः अधो दोषनिवृत्त्यर्थं एतदेव हि साधनम् उद्बुधा इव दोयेषु वशगा इव चन्दुषु जायन्ते मरणायैव कदा श्रवणवर्जिताः जडस्य शुष्कवंशस्य यत्र गन्धि विभेदनम् चित्रं किमु तदा ग्रन्थिभेदः कदा श्रवात् भिद्यते हृदयग्रन्थि चित्यन्ते सर्वसंशयाः क्षीयन्ते चासि कर्माणि शब्दः श्रवणे कृते संसारकर्तमालेव प्रक्षालन पडियसि संसारकर्तमालेव प्रक्षालन पडियसि कदा तीर्थे स्थिते चित्ते मुक्तिरेव बुधे स्मृता एवं प्रपदि वै तस्मिन् विमानम् आगमत् तदा वैकुण्ठवासिभिर्युक्तं प्रस्फुरद्दीप्तिमण्डलं सर्वेषां पश्यतां बेजे विमानं तुन्तुलीसुतः विमाने वैष्णवान् वीक्ष्य गोकर्ण वाक्यमब्रवीत् गोकर्ण उवाच अत्रैव बहवः सन्ति अत्रैव बहवः सन्ति शोधार मम निर्मलाः आनितानि विमानानि न तेषां युगपत्कुतः श्रवणं समपाकेन सर्वेषाम् इह दृश्यते फलभेदः कुतो जातः प्रब्रुवन्तु
हरिप्रिया हरिदासौजो श्रवणस्य विभेदेन फलभेदो अत्र संस्थितः श्रवणं तु कृतं सर्वैः न तथा मरणं कृतं फलभेदस्तदो जादो भजनात् शब्दरात्रम् अवश्यैव प्रेदने श्रवणं कृतं मननादि तदा तेन स्थिरचित्ते कृतं पुरुषम् अतृडं च हदं ज्ञानं प्रमादेन हदं श्रुतं सन्दिग्धो हि हदो मन्त्रो व्यकृचित्तो हदो जपः अवैष्णवो हदो देशो हदं शात्रम् अपात्रकम् हदम् अश्रोत्रिये दानम् अनाचारं हदं कुलम् यस्मासु गुरु वाक्येषु स्वस्मिन् देनत्व पावना मनोदोष जयश्चैव कथायं निश्चला मदिः एवमादि कृतं चेत् स्यात् तदा वै श्रवणे फलं पुनः श्रवन्ति सर्वेषां वैकुण्ठे वसतिरुद्रवम् गोकर्ण नव गोविन्दो गोलोकं दास्यति स्वयं एवमुक्त्वा ययुः सर्वे वैकुण्ठं हरिकीर्तनः श्रावणे मासि गोकर्णः कदा मुचे तदा पुनः सप्तरात्रवदिं भूयः श्रवणं दैः कृतं पुनः कदा समाप्तो यज्जातं स्वयदं तश्च नारद विमाने सह भक्तश्च हरिराविर्बभूवः जय शब्द नम शब्दः तत्र सन् बहवस्तदा माजजन्यत्वनिं चक्रे हर्ष तत्र स्वयं हरिः गोकर्णं तु समालिङ्ग्य अहदत् स्वसदृशं हरिः श्रोत्रज्ञान घनश्यामणे पीतकौसय्य वाससः किरीटेन कुण्डलिनः तदा चक्रे हरिक्षणात् तत्रामये स्थिता जीव आस्पचाण्डाल जातीयः विमाने स्थापितास्ते अभि गोकर्णकृपया तदा प्रवेशित हरिलोके दे यत्र गच्छन्ति योगिनः गोकर्णेत्स गोपालो गोलोकं गोपवल्लभं गोकर्णेत्स गोपालो गोलोकं गोपवल्लभं तदा श्रवणप्रीतो निर्जयो भक्तवत्सलः अयोध्यावासिन पूर्वं यदा रामेण संगताः तदा कृष्णेन दे नीता गोलोकं योग्य दुर्लभं यत्र सूर्यस्य सोमस्य चित्तानं न गति कदा तं लोकं हि कथास्ते तु श्रीमद्भागवत श्रवात् भ्रूम अत्र दे किं बलवन्तमुज्ज्वलं भ्रूम अत्र दे किं बलवन्तमुज्ज्वलं शब्दः यज्ञेन कथासु संचितं कर्णेन गोकर्ण कथा अक्षरो यैः वेदस्थिते गर्भ कदा न भूयः पादम्ब पर्णाशुन देहशोषणैः तपभिरुक्रेण चिरकाल संजितैः योगश्च संयान्ति न धनं गतिं चै वै शब्दः कथा श्रवणेन यान्ति इतिहासमिमं पुण्यं शाण्डिल्योऽपि मुनीश्वरः पठते चित्रकूटस्थो ब्रह्मानंद परिप्रदः आख्यानं एतत् परमं पवित्रं शुद्धं सकृत्वे विदहेत् अघोघं श्राते प्रयुक्तं तत् पितृतृप्तिमावहेत् नित्यं सुबाडात् अवनर्भुवं च श्री पद्मपुराणे उत्तरखंडे श्रीमद्भागवत माहात्म्ये गोकर्ण मोक्षवर्णनं नाम पंचमोध्यायः श्री हरिनव शर्म शरणमः गोपिकार्जुन गोविंद வந்து சப்தாக பாராயண விதி இந்த ஆராதத்துக்கு சொல்லப்படுகிறது பார்க்கலாம். श्री हरिनव शर्म शरण गोपिकार्जुन गोविंद गोविंद जय जानकांत स्मरण जय जय राम राम आंजनेय स्वामी की जय. अथ षष्ठाध्यायः कुमारावचुः षष्ठाध्यायः कुमारावचुः अद्य संप्रवक्ष्यामः शब्दः श्रवणे विधिं सहायर्वसिश्चैव प्राय सत्य विधिस्मृतः दैवक्त्यं तु समाहूय मुहूर्तं प्रच्य यत्नतः विवाह यादृशं वित्तं तादृशं परिकल्पयेत् नवस्य आस्मिनोज्जौ च मार्गशिष्ये शुचिर्नवाः एते मासा कदारम्भे श्रोत्राणां मोक्षसूचकाः मासानां विप्रहेयानि दानि त्याज्यानि सर्वदा सहायाश्चेदरे तत्र कर्तव्यः सोत्यमाश्च ये देशे देशे तदा सेयं वार्ता प्रेष्ये प्रयत्नतः भविष्यति कदाचात्र आगन्तव्यं कुटुम्बिभिः दूरे हरिकथा केचित् दूरे च अच्युतकीर्तनाः श्रियसूत्रादयो ये च तेषां बोधो यदो भवेत् देशे देशे विरक्ता ये वैष्णवाः कीर्तनोत्सुकाः देशेव पत्रं प्रेष्यं च तत् लेखनमिदीरितं सदा मम समाजो भविता सप्तरात्रं सुदुर्लभः अबुरसुरवैव कदाचात्र भविष्यति श्रीबाहुवत् पीयूष बाणाय रसलम्बडः भवन्तश्च तदा शीघ्रम् आयाद प्रेम तत्पराः नावकाश कदाचित् चेद्दिनमात्रं तदा वित्तु सर्वदा आगमनं कार्यं क्षण अत्रैव सुदुर्लभः एवम् आकारणं देशं कर्तव्यं विनयेन च आगन्तुकाणां सर्वेषां वासस्थानानि कल्पयेत् तीर्थे वापि वने वापि गृहे वा श्रवणं मदं विशाला वसुधा यत्र कर्तव्यं तत् कदास्थलं शोधनं मार्जनं भूमेः लेपनं तादमण्डनं गृहोपस्करमुत्सृत्य गृहकोणे निवेशयेत् अर्वाक् पञ्चाहदो यत्नात् आस्तीर्णानि प्रमेलयेत् अर्वाक् पञ्चाहदो यत्नात् आस्तीर्णानि
प्रमेलयत् कर्तव्य मंडप प्रोच्चे कदा कदलीखंडमंडितः फलपुष्पतले विष्टक् विधानेन विराजितः सदुदक्षस्पदचारोभो बहुसंपत् विराजितः वर्तम शब्दलोकश्च कल्पनीय सविस्तरं तेषु विप्रा विरक्ताश्च स्थापनीय प्रबोध्य च पूर्वं देशम् आसनानि कर्तव्यानि यदोत्तरं वक्तश्चापि तदा दिव्यम् आसनं परिकल्पयेत् उदङ्मुखो भवेत् वक्ता श्रोता वै प्राङ्मुखस्तदा प्राङ्मुखश्चेत् भवेत् वक्ता श्रोता उदङ्मुखस्तदा अथवा पूर्वदिज्ञेय पूज्य भोजकमत्यतः श्रोत्रनामागमे प्रोक्त देशकालादिपोपितैः विरक्त वैष्णव विप्रो वेदशास्त्र विशुद्धिकृते दृष्टान्त कुशलो धीरो भक्ता कार्य अधिनिस्पृहः अनेक धर्म विप्रान्ताः स्त्रैण पाखण्डवादिनः सुखशास्त्र कदोच्चारे त्याज्यास्ते यदि पंडिताः भक्तपार्श्वे सहायार्थम् अन्यः स्थाप्यस्तदापितः पंडित संशयच्चेत् लोकबोधन तत्परः वक्त्राक्षौरं प्रकर्तव्यं दिनात् प्रदात्तये अरुणोदये असौ निर्वत्य शौचं स्नानं समाचरेत् नित्यं संक्षेपत कृत्वा सन्त्याद्यं स्वं प्रयत्नतः कदा विघ्नविघाताय गणनादं प्रबोधयेत् पितॄन् संस्तत्य शुद्ध्यर्थं प्रायश्चित्तं समाचरेत् मण्डलं च प्रकर्तव्यं तत्र स्थाप्य हरिस्तदा कृष्णमुत्यस्य मन्त्रेण चरेत् पूजा विधिं क्रमात् प्रदक्षिण नमस्कारान् पूजान्ते स्तुतिमाचरेत् संसार सागरे मग्नं दीनं मां करुणानिधे कर्ममोहगृहीताङ्गं मामुत्तर भवार्णवात् श्रीमद्भागवतस्यापि तदपूजा प्रयत्नतः कर्तव्या विधिना प्रीत्या धूपदीप समन्विता तदस्तु श्रीबलं धृत्वा नमस्कारं समाचरेत् स्तुति प्रसन्नचित्तेन कर्तव्या केवलं तदा श्रीमद्भागवताख्योऽयं प्रत्यक्ष कृष्ण एव हि स्वीकृतोऽसि मया नाद मुक्त्यर्थं भवसागरे मनोरथमदीयोऽयं सबल सर्वदा त्वया निर्विघ्नेनैव कर्तव्यो दासोऽहं तव केशव निर्विघ्नेनैव मनोरथमदीयोऽयं सबल सर्वदा त्वया निर्विघ्नेनैव कर्तव्यो दासोऽहं तव केशव एवं दीनवच प्रोच्य भक्तारं चादुपूजयेत् सम्भूष्य वस्त्रभूषाभिः पूजान्ते तं च संस्तवेत् सुखरूप प्रबोधज्ञ सर्वशास्त्र विशारद एतत् कदा प्रकाशेन मदज्ञानविनाशये तदक्रयणेव पश्चात् कर्तव्य प्रेषयसे मुदा शब्दरात्रं सदा शक्त्या धारणीयत् स एव हि वर्णं पञ्चविप्राणं कदा भङ्गनिवृत्तये कर्तव्यं तैः हरेर्जाप्यं द्वादशाक्षरविद्यया ब्राह्मणान् वैष्णवांश्चान्यां तदा कीर्तनकारिणः तत्वा सम्भोज्य तत्ताज्ञः स्वयमासनम् आविशेत् लोकवित्त धनाकार बुतचित्तं यतस्य च कदा चित्तशुद्धमतिः स लभेत् फलमुत्तमम् आसूर्योदयम् आरभ्य सात्रिप्रहरान्तकम् वाचनीया कदा सम्यक् धीरखण्डं स्वधीमता कदा विराम कर्तव्यो मध्याह्ने अडिगात्मयं तत्कदा मणुकार्यं वै कीर्तनं वैष्णवैस्तदा मलमूत्र जयात्म हि लक्वाहार सुगावहः अविष्यानेन कर्तव्यो ह्येकवारं कदातिना ववर्ष सप्तरात्रं वै शक्तिश्चेत् शृणुयात् तदा कृतवाणं पयपाणं कृत्वा वै शृणुयात् सुगम फलाहारेण वा भाव्यम् एकभुक्तेन वा पुनः सुखसाध्यं भवेत् यत् कर्तव्यं श्रवणाय तत् भोजनं तु वरं मन्ये कदा श्रवणकारकं नोपवास वरप्रोक्तः कदा विघ्नकरो यदि शब्दाः प्रतिदिनं पुंसां नियमान् शृणु नारद विष्णुदीक्षाविहीनानां नाधिकार कदा श्रवे ब्रह्मचर्यम् अधसुप्तिः पत्रावल्यां च भोजनं कदा समाप्तं मुक्तिं च कुर्या नित्यं कदा वृदि त्रिदलं वद तैलं च गरिष्ठानं तदैव च भावतुष्टं पर्यूषितं जह्या नित्यं कदा वृदि कामं क्रोधं मदं मानं मत्सरं लोभमेव च तम्बं मोहं तथा द्वेषं दूरयश्च कदा वृदि वेद वैष्णव विप्राणां गुरुगो वृदिनां तथा स्थिरराजमहदां निन्तां वज्जयत्य कदा वृदि रजस्फलान् त्यजं लेच्च पदितप्राप्तिकैस्तदा त्यजद्विट् वेदवाक्यश्च न वदित्य कदा वृदि सत्यं शौचं दया मौनम् आद्यमं ऋणीयं तदा उदारमानसं तत्वत् एवं कुर्यात् कदा वृदि उदारमानसं तत्वत् एवं कुर्यात् कदा वृदि दरिद्रस्य क्षयरोगे निर्भाग्य पापकर्मवान् अनपत्य मोक्षकामः शृणुयाश्च कथामिमाम् अपुष्पकाकवन्त्या च वन्द्या च मृदार्पका श्रवद्गर्भाच्छया नारी तया श्राव्य प्रयत्नतः एदेषु विधिना श्रावे तदक्षयधरं भवेत् अत्युत्तमा कदा दिव्या
कोडियज्ञ फलप्रद एवं कृत्वा व्रतविधिम् उद्यापनम् अदाचरेत् जन्माष्टमी व्रतमिवः कर्तव्यं फलकाङ्क्षिभिः अकिञ्चनेषु भक्तेषु प्रायोनोद्यापनाग्रहः श्रवणेनैव बोधास्ते निष्काम वैष्णवा यदः एवं नवाहयज्ञस्मिन् समाप्ते श्रोतृभिस्तदा पुस्तकस्य च वक्तुश्च पूजा कार्या अधिभक्तितः प्रसाद तुलसीमाला श्रोतृभ्यश्चात् दीयताम मृदङ्गताललितम कर्तव्यं कीर्तनं ततः जय शब्दं नमः शब्दं संघ शब्दं च कारयेत् विप्रप्य याचकेभ्यश्च वित्तमन्नं च दीयतां विरक्तश्चेत् भवेत् श्रोता ईदा वाचा परे अहनि गृहस्थश्चेत् तदा होमः कर्तव्य कर्मशान्तये प्रतिश्लोकं तु जुह्यात् विधिना दशमस्य च पायसं मधु सर्भश्च तिलान्नादिक संयुतं अथवा हवनं कुर्यात् गायत्र्या सुसमाहितः तन्मयत्वात् पुराणस्य परमस्य च तत्परः होमासक्तो बुधौ सौम्यं तत्फलसिद्धये नानाचित्र निरोधार्थं न्यूनाधिकदानयोः दोषयो प्रशमार्थं च पठेन्नाम सहर्षकं तेन स्यात् सबलं सर्वं नास्ति अस्मात् अधिकं यदः द्वादश ब्राह्मणान् पश्चात् भोजयेन् मधुवायसैः तद्यात् सुवर्णं देनं च व्रतपूर्णत्वहेतवे शक्तो फलत्रयम् इदं स्वर्णसिंह विधाय च तत्रास्य पुस्तकं स्थाप्य लिखितं ललिताक्षरं सम्भुज आवाहनात्यैः तत् उपचारैः सदक्षिणं वस्त्रभूषणकन्तात्यैः पूजिताय यथात्मने आचार्याय सुधे दत्त्वा मुक्तः स्यात् बहुपन्तनेः एवं हृदय विधाने च सर्वपापनिवारणे फलदं स्यात् पुराणं तु श्रीमद्भागवतं शुभं धर्मकामर्थमोक्षाणां साधनं स्यान्न संशयः कुमारौचः यदि कथितं सर्वं किं भूयः श्रोतुमिच्छसि श्रीमद्भागवते नैव मुक्ति करेस्थिते कुमारौचः यदि कथितं सर्वं किं भूयः श्रोतुमिच्छसि श्रीमद्भागवते नैव मुक्ति करेस्थिते सुदुवाच यद्यक्त्वा देश महात्मनः प्रोचुर्भागवतीं कथं सर्वपापहरं पुण्यं मुक्ति प्रदायिनीं शृण्वतां सर्वबोधानां शब्दाहं नियदात्मनां यदा विधि यद्ददो देवं दुष्टभव पुरुषोत्तमं तदन्ते वैराग्य भक्तीनां पृष्ठता परा तारुण्यं परमं चावत् सर्वभूत मनोहरं नारदस्य कृतात् अभूत् सिद्धे स्वीय मनोरथे कृत सर्वांगः परमानंद संवृतः एवं कदा समागन्य नारदो भगवत्प्रियः प्रेमगत्कथया वाचा तानुवाच कृताञ्जलिः नारदोवाच धन्योऽस्मि अनुगृहीतोऽस्मि भवद्भिः करुणापरैः अद्य मे भगवान् लब्धः सर्वपापहरो हरिः श्रवणं सर्वधर्मेभ्यो परं मन्ये तपोधनः वैकुण्ठस्थ यद कृष्णः श्रवणात् यस्य लप्यते सुदोवाच एवं प्रभृति वै तत्र नारदे वैष्णवोत्तमे परिभ्रमण समायतः शुभो योगेश्वरस्तदा तत्राययौ षोडशवार्षिकस्तदा व्यासात्मजो ज्ञानमहात्म्यचन्द्रमाः कदावसाने निजलाभपूर्णः प्रेम्णा पठन् भागवतं शनैः शनैः दृष्ट्वा सदस्य परमोरि तेजसं सत्यसमुत्थाय तदुर्महासनं प्रीत्या सुरशिस्तम् अभोजयत् सुगं स्थित अवदत् संशुद्धता अमलां निग्रह शिशुवाच निगमकल्पतरुर्गलितं फलं सुखमुखात् अमृतत्रपसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि पावकाः धर्म प्रोजितकैतव अत्र परमो निर्मत्सरणं सदं वेद्यं वास्तवम् अत्र वस्तु शिवदं तापत्रयोन्मूलनं श्रीमद्भागवते महामणिकृते किं वा परेश्वरः सत्यहृत्य अवरुध्यते अत्र कृतिभिः शुश्रूषुभिस्तक्षणात् श्रीमद्भागवतं पुराणतिलकं यद्वैष्णवानां दलं यस्मिन् पारमांस्यम् एवम् अमलं ज्ञानं परं गीयते यत्र ज्ञानविरागभक्तिसहितं नैष्कर्म्यम् आविष्कृतं तत्शृण्वन् प्रपठन् विचारणपरो भक्त्या विमुच्य नरः स्वर्गे सत्यस्य कैलासे वैकुण्ठे नास्त्ययं रसः अद पिबन्त सद्वाक्या मामा मुञ्चद कर्हिचित् सदुवाच एवं ब्रवाणे सदि वादरायणो मध्य सभायं हरिरापिरासित् प्रहलादपल्गोत्तव फाल्गुणादिभिः व्रत सुरशिस्तम् अभोजयश्च तान्
दृष्ट्वा प्रसन्नं महदासने हरिं ते चक्रे कीर्तनम् अकृतस्तदा अभोपवन्य कमलासनस्तु तत्र गमत् कीर्तनं दर्शनाय प्रहलादस्ताळधारी हरळगदितया च उत्तमकांस्यधारी वीणाधारी सरर्षिः स्वरकौशलतया राहुगतार्जुनो अभूत् इंद्र अवादन मृतकम जय जय सुगराः कीर्तनदे कुमार यत्राग्रे भावभक्त सरस रचनया व्यासपुत्रो बभूव अनन्तमत्य त्रिगमेव तत्र भक्त्यादिगानं नडवत्सु तेजसम् अलौकिकं कीर्तनवेद दीक्ष्य हरिप्रसन्न अभिभवजो वच अब्रवीत्तत् मत्तोवरं भाववृदात् वृणत्वं प्रेद कदा कीर्तनतो अस्मि साम्प्रतं श्रुत्वे तत्वाक्यं मदिप्रसन्न श्रुत्वे तत्वाक्यं मदिप्रसन्नाः प्रेमत्र चित्त हरिमोचरेदे नकाः कादासुच्च सर्वभक्तैर्येभिस्त्वया भाव्यमिति प्रयत्नात् मनोरथायं परिपूर्णनीयस्तदैति च उक्त्वा अन्तरदीयताच्युतः प्रधानमत्त चरणेषु नारदस्तदा सुगादीनपि तापसंश्च अधप्रहृष्ट परिनष्टमोहः सर्वे ययुः पीत कथामृतास्ते भक्तिसुताप्यं सखरक्षिता सा शास्त्रे स्पगीय अपि कदाशुकेन अदो हरिर्भागवतस्य सेवनात् चित्तं समाख्यादिः वैष्णवानां दारिद्र्यदुःखज्वरदाहितानां मायापिशाचि परिमत्तितानां संसारसिन्धौ परिबाधितानां क्षेमाय वै भागवतं प्रगच्छति श्रवण उवाच सुखेन उक्तं कदा राज्ञे गोकर्णेन कदा पुनः सुरश्ये कदा ब्राह्मे चिन्ति मे संशयं त्वमम् सुदुवाच आकृष्ण निर्गमात् त्रिंशत् वर्षाधिक कदे खलु नवमिदौ नवस्यच्च कदारम्भं सुख अकरोत् परिषत्सु श्रवणान्ते च खलु वर्षशतत्वये सुते शुचौ नवम्यां च देन च अकथयत् कथं तस्मादपि खलु प्राप्ते 30 वर्षगते सति ओचरुज्ये स्थिते पक्षे नवम्यां ब्रह्मणसुतः इत्यदत्ते समाख्यातं यत्पृष्टोऽहं त्वयानघ खलु भागवती वार्ता भवलोकविनाशिनी कृष्णप्रियं सकलकल्मषनाशनं च मुक्त्येकहेतुमिह भक्तिविलासकारी सन्त कदानघमिदं विपदादरेण लोके हि तीर्थपरिशीलन सेवया किम् स्वपुरुषमभिवेक्ष्य पाशहस्तं वदति यमः किल तस्य कर्णमूले परिहर भगवत् कदासु बन्तान् प्रभुरहम् अन्यनृणां न वैष्णवानाम् असारे संसारे विषयविषसङ्गाकुलदीयः असारे संसारे विषसङ्गाकुलदीयः क्षणात्तं क्षेमात्तं पिबत सुखगाद तुलसुधां किमत्तं व्यर्थं वो व्रजित कुपदे कुत्सितगदे परिषत् साक्षी यत्श्रवणकथ मुक्तियुक्तिकथने रसप्रवाह संस्थेन श्रीशुकेन हृदा कदा खण्डे सम्पद्यते येन स वैकुण्ठ प्रभुर्भवेत् इति च परमगुह्यं सर्वसिद्धान्तसिद्धं सपदि निगदितं ते शास्त्रपुञ्जं विलोक्य जगति सुखकथादो निर्मलं नास्ति किञ्चित् पिब परसुखहेतुर्द्वादशस्कन्धसारं ये दम्यो नेदतया शृणोति भक्त्या यश्चैनं कथयति शुद्धवैष्णवाक्रे तौ सम्यक् विधिकरणात् फलं लभेत् यादात्यान्न हि भुवने किमप्यसाध्यम् इति श्री पद्मपुराणे उत्तरखण्डे श्रीमद्भागवत महात्म्य श्रवण विधिकथनं नाम 6 अध्यायः समाप्तमिदं श्रीमद्भागवत महात्म्यं हरिः ओं तत्सत् श्री हरे नमः शरणं नमः गोपिका जीवनस्मरण गोविंद गोविंद जय जानिकांत स्मरण जय जय राम राम इतोड़ வந்து பாகவத மகாத்மியம் பூர்த்தி அடைந்த பாராயணம் அது முதல் ஸ்கந்தம் பாராயணம் பண்ணோம் முதல் ஸ்கந்தம் பாராயணம் பண்ணலாம் முதல் ஸ்கந்தம் ஸ்ரீமத் பாகவத அது வந்து நம்ம அப்புறம் பாராயணம் பண்ணலாம் சரி முதல் ஸ்லோகம் சொல்லி பாராயணம் பண்ண முதல் ஸ்லோகம் படிச்சுட்டு பூர்த்தி பண்ணிடலாம் ஓம் நமோ பகவதே வாசுதேவ श्रीमद् भागवत महापुराण प्रथम स्कंधः प्रथम अध्यायः जन्माद्यस्य यदो अन्वयाति इतरश्च अर्थेषु अभिज्ञस्वराट् तेन ब्रह्म हृदय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिं मृदां यदा विनिमयः यत्र स्वर्गामृषा दाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि राम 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 स्वस्ति प्रजाप्य परिपालयन्तां न्यायेन मार्गेण महिमैषः को ब्राह्मणे सोमस्ते नित्यं लोकाः समस्ता सुखिनो भवन्ति कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत् सकलं परस्मै नारायणाय समर्पयामि राम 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 श्री राम संगीत की जय श्रीमद् भागवत भगवान की जय आंजनेय स्वामी की जय सकल साधु मंडली की जय राम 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 राम
राम राम राम राम राम राम राम राम राम राम राम राम राम